प्रजापतिम् अग्निशिष्टकृत दश एता देवताः पञ्चगव्याहुत्या अन्येन शिष्टकृतमग्नाग्नि इदमस्तामनेन सह श्री सोमेश्वर महादेव प्रियंतां तत्सत्श्री पाणिसत्कृष्णार्पणमस्तु। ह्या सगळ्या आरती जास्त अभिषेक हरि ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो ऋतुमात्यरिषाशाङ्गलम् पुरुषेदं सर्वमद्भुतं यच्चन्द्रमृतकुलशेषान्मनातिरोहति एतावानसमयमातृष्टायामश पुरुषापादस्य विश्वङ्गानतिपादस्य मदन्दिवे त्रिपादूर्गवे पुरुषपादस्य हावत्खनः ततो विष्णुरासनस्तस्मात् तस्मात् विराजयति पुरुषः एकैकसमानसकृते तस्मात् विराजयति पुरुषः स जातो अत्यति पश्चात् भूमिमधोपरः तस्य तस्मात् विराजयति पुरुषः स जातो अत्यति पश्चात् भूमिमधोपरः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो श्रवणो ददातु कुबेर